अथ कालाः निरूप्यन्ते विशतं जातकर्मणः विष्णुगर्ग प्रभृतिभिः मुनिभिः सम्प्रकीर्तिताः। विष्णुः गर्गः इत्यादयः मुनयः सन्ति। तैः पुनः जातकर्मस्य कश्चन उक्तः तत्समयं वयं स्फुटतया निरूपयामः इत्युच्यते। विष्णुः एवम् उवाच। विष्णुः इति कश्चन स्मृतिकारः। सः वदति जातकर्म ततः कुर्यात् पुत्रे जाते यथोदितं स्वस्वगृहोक्तमिति शेषः ततः स्नानान्तरम् इत्यर्थः। यदा पुत्रस्य उत्पत्तिर्भवति तदानीं शास्त्रोक्तरीत्या जातकर्माख्यं कर्म करणीयम्। स्वकीयगृह्यसूत्रे यदुक्तं वर्तते तदनुसृत्य तत्कर्म समाचरणीयम्। ततः इत्यस्य अर्थः कः इति चेत् स्नानानन्तरम् इत्यर्थः। ततः कुर्यात् इत्यस्य स्नानानन्तरं जातकर्म करणीयम्। तथा च संवर्तः एवं वदति जाते पुत्रे पितृस्नानं सचैलं तु विधीयते। पुत्रे जाते सति पितुः सचैलं स्नानं विधीयते। अर्थात् यद्वस्त्रं तेन धृतं वर्तते तद्वस्त्रेण साकं सः स्नानं कुर्यात् इति उच्यते। जाबालिः एवं वदति पुत्रोत्पत्ति कार्यमित्याह स्नानं शीतोदकैस्तथा कुर्यान्नैमित्तिकं स्नानं शीताद्भिः कार्यमेव च इति। पुत्रोत्पत्ति समये स्नानं पुनः शीतजलेन करणीयम्। अनन्तरं पुत्रोत्पत्तिं निमित्तीकृत्य पुनः शीतजलेनैव स्नानं करणीयम्। स्नानम् अवश्यं कार्यमेव इति उक्तम्। अयं तु विशेषः। स्नानं करणीयम् इति वर्तते, परन्तु अत्र उच्यते शीतजलेनैव स्नानं करणीयम् इति उक्तम्। शीतोदकैस्तथा कुर्यान्नैमित्तिकं स्नानं शीताद्भिः कार्यमेव च इति। शीतजलेनैव स्नानं करणीयम् इत्युच्यते। रात्रावपि च कर्तव्यं स्नानं पुत्रस्य जन्मनि। पुत्रजन्म कदा भवति इति कोऽपि न जानाति। यदा रात्रौ भवति चेत् किं करणीयम्? यदा पुत्रजन्मनः वार्ता श्रूयते तदानीं रात्रावपि स्नानं करणीयम् इति उच्यते। यदा पुत्रोत्सवः भवति, यज्ञस्य अवसानं भवति, तदानीं सूर्यसङ्क्रमणं यदा भवति, राहोः दर्शनं यदा भवति, अर्थात् चन्द्रग्रहणादिकं यदा भवति, तदा रात्रिस्नानं प्रशस्तं। रात्रौ अपि स्नानं करणीयम्। प्रातःकाले स्नातुं शक्यते, किं कथं वा रात्रौ स्नानं करणीयम् इति चेत् यदि ग्रहणकालः भवति, रात्रौ चन्द्रग्रहणं, सामान्यतः रात्रौ चन्द्रग्रहणं भवति, तदानीं किं स्नानं क्रियते वा न वा? तद्वदेव रात्रौ यदि पुत्रोत्पत्तिर्भवति तदानीमपि पित्रा स्नानं करणीयम् इत्युच्यते। रात्रिस्नानं प्रशस्तम्। तद्विहाय निमित्तम् अस्ति चेदेव रात्रौ स्नानं करणीयम्। निमित्ताभावे इदानीं केचन एवं कुर्वन्ति, कार्यं सर्वं समाप्य ऐटी बीटी इत्यादि कार्यं समाप्य रात्रौ 10:00 गृहं प्रत्यागच्छन्ति। अनन्तरं किं कुर्वन्ति? स्नानं कुर्वन्ति रात्रौ। तथा न करणीयम्। रात्रौ स्नानं निषिद्धम्। निमित्तसत्त्वे रात्रौ अपि स्नानं करणीयम्, अनिमित्ते स्नानं न करणीयम् इति उच्यते। अपि च दर्शने स्नानं प्रशस्तं नान्यथा निशि। यज्ञे औव्रते स्नानग्रहणं दानस्यापि प्रदर्शनार्थम्।
यज्ञस्य औभृतस्नानम् इति अत्र उक्तम्। अत्र स्नानं करणीयम् इति उच्यते। किं दानं करणीयं वा? पुत्रोत्पत्त्यनन्तरं यद्यपि किं वर्तते, पुत्रोत्पत्तिं यदा शृणुमः तस्मिन्नेव क्षणे किञ्चित् दानं कर्तव्यम् इति नियमो वर्तते। ಈ ದಾನ ಸ್ವೀಕರಣಾರ್ಥಂ ಯಃ ಕೋಪಿ ಬ್ರಾಹ್ಮಣಃ ರಾತ್ರौ एकवादने न भवति, तदानीं किं करणीयं? ब्राह्मणम् उद्दिश्य एकस्मिन् स्थाने ब्राह्मणाय तुभ्यम् इदं पुत्रोत्सवनिमित्तम् इदमहं दास्ये इति सङ्कल्पं विधाय एकत्र दानं यद्वस्तु वर्तते, धनादिकं वा द्रव्यं वा तत्र निक्षेपणीयम्। एवं करणीयं रात्रौ अपि। एवञ्च दानार्थं पुनः रात्रिस्नानमपि आवश्यकं भवति इति उच्यते। यतः पुत्रोत्पत्त्यनन्तरं तस्य सूतकं भवति, अतः एकवारं स्नात्वा अनन्तरं दानं करणीयम् इत्युच्यते। पुत्रजननानन्तरं स्नानं पुनः कुत्र करणीयम् इति विचारः वर्तते। इदानीं तथा न भवति कर्तुम्। पूर्वं कथमासीत् इति चेत् नदीं प्रति गत्वा स्नातव्यम् अथवा तटाकं प्रति गत्वा स्नातव्यम् इति वर्तते। पुत्रोत्सवं श्रुत्वा सचेलं स्नानं बहिः करणीयम्। एवञ्च नैमित्तिककर्मसु स्नानदानादिकं रात्रौ अपि कुर्यात् इति नियमः वर्तते। स्नानञ्च पुत्रजनने बहिरेव प्रशस्यते, श्रुत्वा तु पुत्रजनं सचैलं बहिराचरेत्। नैमित्तिके तु कर्तव्यस्नानदाने च रात्रिषु इति उक्तम्। अस्मिन् काले कथं करणीयम् इति अस्माभिरेव विचिन्त्य तत् स्वीकरणीयं भवति, अन्यथा ज्येष्ठाः मार्गदर्शनं कुर्वन्ति। रात्रौ स्नानं न कुर्वीत दानं चैव विशेषतः, नैमित्तिकं तु कुर्वीत स्नानं दानं च रात्रिषु। पुत्रजन्मनि स्नानं च नैमित्तिकमिति ऋतं तदेव उच्यते। यद्यपि रात्रौ पुनः दानं न करणीयं, स्नानमपि न करणीयम् इति वर्तते। व्यासः एवं वदति। अतः विशेषरूपेण दानमपि नास्ति, स्नानमपि नास्ति, परन्तु नैमित्तिकस्नानं दानं रात्रौ अपि कर्तव्यम् इति वर्तते। यदा पुत्रस्य जननं भवति, पुत्रजन्मकालः एतन्निमित्तं भवति। एवञ्च एतत् कर्म यद्वर्तते तद् नैमित्तिकं कर्म इत्युच्यते। निमित्तसद्भावात् रात्रौ अपि दानं स्नानं कर्तुं शक्यते इत्युक्तम्। तत्र व्यासः पुनः वदति, ग्रहणोद्वाह संक्रांति यात्रार्ति प्रसवेषु च दानं नैमित्तिकं ज्ञेयं रात्रावपि न दुष्यति। पुत्रजन्मनि यात्रायां शर्वर्यां दत्तमक्षयम्। अस्मिन् विषये व्यासः इति कश्चन स्मृतिकारः वदति, ग्रहणं, विवाहः, संक्रमणं, यात्रा, रोगः, पुत्रप्रसवः इत्यादि संदर्भेषु यद्दानं दीयते तद्दानं नैमित्तिकं दानम् इति भवति। एवञ्च दानं रात्रौ अपि करणीयं भवति, दोषो न भवति। यदा पुत्रोत्सवः भवति, पुनः यात्रायां पुनः रात्रावपि यद्दानं कृतं तद्दानम् अक्षयं फलं प्रयच्छति इति व्यासः उवाच। रात्रिस्नाने विशेषं तु ऋषिः साङ्ख्यायनो ब्रवीत्, दिवा यदा कृतं तोयं कृत्वा स्वर्णयुतं तु तत् रात्रिस्नाने तु सम्प्राप्ते स्नायात् अल किमपि वर्तते अनिलसन्निधौ इति रात्रौ तटाकादिगमन अशक्तौ इति भावः। रात्रौ स्नानं कर्तुं शक्यते इति साङ्ख्यायन ऋषिः विशेषं वदति। काले यज्जलमानीतं तस्मिन्नेव तज्जलमेव स्वीकृत्य स्नानं कर्तुं शक्यते।
तस्य जलस्य शुद्धिर्वर्तते वा तदानीम् इति चेत् अतः किं करणीयम् किञ्चित् सुवर्णं जलमध्ये स्थापनीयम् तदानीं तज्जलं शुद्धं भवति अयं विशेषविचारः ज्ञातव्यः ज्ञातं वा जलस्य कथं वा शुद्धीकरणं यदा अस्माकम् अङ्गुल्याम् अङ्गुलीयकं यद्भवति तदङ्गुलीयकं तदानीं जले किञ्चिदिव स्थापयित्वा पुनः निष्कास्य अनन्तरं तेन जलेन यदि स्नानं क्रियते तज्जलं शुद्धं जलम् इत्येव मन्यते रात्रिस्नानं यदा भवति तदानीं वायोः सन्निधौ स्नानं कुर्यात् इति वर्तते अनलसन्निधौ न अनिलसन्निधौ स्नायात् अनिलसन्निधौ अनिलः वायोः सन्निधौ इति वर्तते यत्र वायुः प्रचलति तत्र इति वक्तव्यम् एवं प्रातःकाले दानीतं जलं तत्र सुवर्णं निक्षिप्य रात्रौ स्नानं यदि क्रियते तर्हि तदपि जलं शुद्धमेव भवति तेन जलेन अस्माकं पुण्यमपि उपलभ्यते रात्रिस्नानप्रसङ्गे नदीं प्रति तटाकं प्रत्यपि
तदा यदि न शक्यते तर्हि जन्नाशोचानन्तरम् इति वर्तते। तदप्यामेन कर्तव्यं श्राद्धं वै पुत्रजन्मनि नान्दी श्राद्धं कथं कर्तव्यम् इति वर्तते। अतः तत्र जातकर्मणः पूर्वं नान्दी कर्तव्यम् इत्यत्र नान्दी मध्ये किमपि अन्नादिकं निक्षेप्तुं न शक्यते इति दृष्ट्या अतः किं क्रियते तदानीं पुत्रजन्मनि नान्दी श्राद्धम् आमद्रव्येन करणीयम् इति उच्यते। अतः तत्रैव तण्डुलान् निक्षिप्य तन्मध्ये किं ताम्बूलं तत्र निक्षिप्य तन्मध्ये नान्दीश्राद्धं क्रियते। एतस्मिन् विषये गौतमः वदति आमश्राद्धं ततः कुर्यात् दानं दद्यात्तु शक्तितः आमद्रव्येण पुत्रजननानन्तरं नान्दीसमाराधनं श्राद्धं कर्तव्यम् अस्माकं शक्तिम् अनुसृत्य किञ्चिदिव दानमपि देयं भवति इति उच्यते। प्रचेताः किं वदन्ति? प्रचेताः इत्यस्य अर्थः कः? प्रचेता वरुणः पाशी इति वर्तते। प्रचेताः इत्युक्ते वरुणः स्त्रीशूद्रः स्वपटश्चैव जातकर्मणि वाप्यत आमश्राद्धं सदा कुर्यात् विधिना पार्वणेन तु स्वपचः स्वयं स्वपचः इत्यस्य अर्थः कः? स्वयं पचते इत्यर्थः, न श्वपचः स्वपचः इत्यर्थः। स्वयं पाकः इति इदानीम् उच्यते। स्वयं पाकी कश्चित् भवति स एव स्वपच इति उच्यते। स्त्री भवतु शूद्रो वा भवतु स्वयं पाको वा भवतु जातकर्मण प्रसंगे पुनः पार्वणविधानेन आमश्राद्धं करणीयम्। प्रचेताः अर्थात् वर्णः इति कश्चन स्मृतिकारः सः देवः वर्णः न प्रचेताः इति कस्यचित् मुनेः नामधेयं वर्तते। स तु वदति अस्मिन् स्मृतिश्लोके स्वपच इत्यस्य स्वयं पाकः स्वयं पाकं यः करोति सः स्वपचः इति अत्र आहूयते इत्युक्तम्। यत्पुनर्व्यासेन उक्तं व्यासोवाच अत्र व्यासः इदानीं व्यास उवाच द्रव्याभावे द्विजाभावे प्रवासे पुत्रजन्मनि हेमश्राद्धं प्रकुर्वीत यस्य पत्नी रजस्वला तत् आमद्रव्यालाभे इति चन्द्रिकायाम् उक्तं तदयुक्तं प्रवासपुत्रजन्मर्तु तीर्थवत् देशविप्लवे ग्रहणे संक्रमे वह्नौ हेम्ना वामेन वा भवेत् इत्यादि वचनबलात् हेमामश्राद्धयोर्विकल्पस्य कालादर्शे विकल्पितत्वात् तस्मात् विकल्प एव इत्युच्यते। व्यासः वदति द्रव्याभावे ब्राह्मणोऽपि रात्रिमध्ये द्विवादने पुत्रस्य जन्म भवति तदानीं कथं वा जातकर्म करणीयं भवति। दानं स्वीकर्तुं कोऽपि ब्राह्मणः कथं वा तदानीं यदि वर्षाकालो भवति तस्मिन् दीर्घे वर्षे कथं वा ब्राह्मणः उपलभ्यते अस्माकं यात्रायां कथम् उपलभ्यते इत्यादि प्रश्नाः बहवः भवन्ति। अतः ब्राह्मणाभावे प्रवासार्थं ये गच्छन्ति तदानीं पुत्रोत्सवः यदा भवति यस्य पत्नी रजस्वला भवति तदानीं पुत्रो जन्मोत्सव समये हिरण्यश्राद्धं करणीयम् इत्युच्यते। एतत् कथम् उच्यते? सैव पत्नी इदानीं पुत्रं प्राप्नोति रजस्वला कथं भवितुमर्हति इति चेत् तथा न एकस्य पुरुषस्य बह्व्यः पत्न्यः वर्तन्ते तदानीं किं भवति? एका पत्नी
इदानीं पुत्रं प्राप्तवती, अपरा पत्नी रजस्वला भवति, तदानीं कथम् इति विचारः। अतः तदानीं जातकर्म करणीयं भवति। अस्मिन् प्रसंगे पुनः यदि अन्या स्त्री अन्या पत्नी रजस्वला भवति तदानीम् अन्यस्य पुत्रस्य जातकर्म करणीयं। तत् शास्त्राद् आगतमस्ति इदं कर्म। अतः एतस्मिन् विषये हिरण्यश्राद्धं करणीयम्। आमद्रव्यं दातुम् अपि यदि न उपलभ्यते तदानीं चन्द्रिका इति निबन्धग्रन्थे व्यासस्य अयमभिप्रायः लिखितो वर्तते। अतः अतः एवं करणीयम् इति अर्थः। परन्तु एतन्न युक्तम् इति तस्मात् विकल्प एव इति, तस्मात् विकल्पः इति उच्यते। अर्थात् एतदुच्यते किम् तदुच्यते प्रवासः, पुत्रजन्म, स्त्रीरजस्वलादोषः, तीर्थक्षेत्राणां गमनं, देशे कदाचित् विप्लवः, ग्रहणं, संक्रमणम् अथवा वह्निना प्रतिबन्धः इत्यादिषु प्रसंगेषु हिरण्यश्राद्धम् अथवा आमश्राद्धं वा कर्तुं शक्यते इति वचनबलात् हिरण्यश्राद्धम् अथवा आमश्राद्धम् इति यद्वर्तते तन्मध्ये यत्किमपि एकं कर्तुं शक्यते इति कालादर्शग्रन्थे विकल्पः उक्तः। हेमश्राद्धामश्राद्धयोर्मध्ये यत्किमपि कर्तुम् अर्हति इत्युक्तत्वात् तयोर्मध्ये हिरण्यश्राद्ध आमश्राद्धयोर्मध्ये एव विकल्पः इति ज्ञातव्यम्। तद्विहाय नान्दीश्राद्धं कर्तव्यं वा न कर्तव्यम् इति तस्मिन् विकल्पः नास्ति। हिरण्यश्राद्धं वा आमश्राद्धं वा इत्यस्मिन् विषये विकल्पः इत्येव उच्यते। आदित्यपुराणे जातश्राद्धे पक्वान्न निषेधो दर्शितः। जातश्राद्धेन दद्यात्तु पक्वान्नं ब्राह्मणेष्वपि यस्माच्चान्द्रायणात् शुद्धिः तेषां भवति नान्यथा। आदित्यपुराणे किमुच्यते? जातकर्म नान्दी समाराधनेषु श्राद्धेषु पक्वान्नं यद्वर्तते तस्य निषेधः दर्शितः। पक्वान्नं नाम किम्? आमद्रव्यमेव दातव्यं। पक्वान्नं पक्तं यदन्नं वर्तते तत् श्राद्धं प्रति उपयोक्तुं नार्हति इत्युच्यते। जातकर्म नान्दी समाराधनेषु ब्राह्मणानामपि पक्वान्नं न देयम्। पक्वान्नं ब्राह्मणैः यदि भुज्यते तर्हि तेषां चान्द्रायणव्रतेन शुद्धिर्भवति, अन्यथा तेषां शुद्धिर्न भवति। तस्मात् जातकर्मणः नान्दी समाराधनम् इति वर्तते तस्मिन् प्रसंगे पक्वान्नं न दातव्यम्, पक्तम् अन्नं न दातव्यम् इति उच्यते। आमश्राद्धं करणीयम्। एतत् अशौचमध्येऽपि कर्तव्यम् इत्याह प्रजापतिः। आशौचेत समुत्पन्ने पुत्रजन्म यदा भवेत् कर्तुस्तात्कालिकी शुद्धिः पूर्वाशौचेन शुध्यति। कदाचित् एवं भवति, जातकर्म करणीयम्, आशौचसमयः भवति, तदानीमपि अन्यात् तस्यैव भर्तुः अन्या काचित् पत्नी वर्तते। सा दिनत्रयात् पूर्वं सा प्रसूता, तस्याः पुत्रः सम्पन्नः। एवञ्च इदानीं तस्याः भर्ता अयमेव, सूतकं वर्तते तस्य। एवञ्च आशौचमध्ये पुनः अन्या स्त्री अपरा स्त्री इदानीं पुत्रं प्राप्नोति। तदानीं कथं वा जातकर्म करणीयम्? एकस्याः पत्न्याः
एकस्य एकां पत्नीम् उद्दिश्य यत् आशौचमागतमस्ति तन्मध्ये जातकर्म कथं कर्तुं शक्यते इति चेत् प्रजापतिर्वदति आशौचे तु समुत्पन्ने पुत्रजन्म यदा भवेत् तत्र तात्कालिकी शुद्धिः भवति पूर्वाशौचेन शुध्यति। अतः पुत्रजन्म यदि भवति तर्हि कर्तुः तात्कालिकी शुद्धिर्भवति पूर्वाशौचेन तत् शुद्धं भवति इत्युच्यते। मृताशौचे विशेषं तु जातूकर्ण्यो ब्रवीन्मुनिः नैव जाताशौचः अशौचं न मृताशौचं भवति किं कुर्मः इति चेत् मृताशौचे जातूकर्ण्यमुनिः एवं विशेषं वदति मृताशौचे तु सम्प्राप्ते पुत्रजन्म यदि भवति मृताशौच अनन्तरमेव जातकर्म नामकरणादिकं करणीयम्। जाताशौचं यदि प्राप्यते तर्हि तस्मिन् प्रसंगे पुत्रजन्म भवति चेत् जननानन्तरमेव तात्कालिकी शुद्धिर्भवति। अतः जातकर्म नामकरणादिकं कर्तुं शक्यते इति उच्यते। कालभेदं तु जातेष्टे जातेष्टर् जाते जात किमपि वर्तते तत्र किं वर्तते जातेष्टिः जातेष्टेर्भगवान् विष्णुरब्रवीत् जातकर्म ततः कुर्यात् पुत्रे जाते यथोदितम्। जातेष्टिः इति इष्टिः वर्तते यागः वर्तते। स्मृतिकारः वदति जातेष्टेः कालभेदं विष्णुः इति स्मृतिकारः वदति। पुत्रजन्मानन्तरं शास्त्रोक्तं जातकर्म करणीयम्। सूतकस्य अन्ते शास्त्रमनुसृत्य जातेष्टिकर्म करणीयम् यतः वेदविहितत्वात्। सूतकस्य अन्ते एव जातेष्टिकर्म पर्वकाले करणीयम् इति जातेष्ट्यधिकरणे व्यवस्था कृता वर्तते इत्युच्यते। पुत्रजन्मदिन दिवसे ब्राह्मणानां प्रतिग्रहो न दोषाय इत्याह वृद्ध याज्ञवल्क्यः। पुत्रजन्मनि ब्राह्मणानां दानस्वीकरणं भवति वा? यतः पुत्रजन्मानन्तरं तस्य ब्राह्मणस्य आशौचं वर्तते, जाताशौचं वर्तते, तस्मात् किं दानं स्वीकर्तुं शक्यते वा इति चेत् ब्राह्मणाः दानं दातुं यदा अर्हन्ति तदानीं दानं स्वीकर्तुमपि अन्ये ब्राह्मणाः अर्हन्ति, दोषः नास्ति इति वृद्धयाज्ञवल्क्यः उवाच। पुत्रजन्मदिवसे यजमानः यद्यद्ददाति सुवर्णं वा भूमिं वा गां वा अश्वं वा अजं वा वस्त्रं वा शय्यां वा आसनं वा तत्सर्वमपि दानं ब्राह्मणैः स्वीकरणीयम् इत्युच्यते। तथा प्रतिग्रह विप्रैः कार्यः। हिरण्यभूग गवाश्व अज वासः शय्यासनादिषु प्रतिग्रहः विप्रैः कार्यः दोषो नास्ति। पक्वान्न प्रतिग्रहे तु दोषः भवति। तत्त सर्वं प्रतिग्राह्यं कृतान्नं तु विवर्जेत्। यस्य आशोचं वर्तते तस्मात् अन्नं न स्वीकरणीयम्। यस्य मृताशोचं वा जाताशोचं वा यस्य ब्राह्मणस्य वर्तते तद्धस्तात् अन्नं न स्वीकरणीयं भवति। तत्त सर्वं प्रतिग्राह्यं कृतान्नं तु विवर्जेत्। तेन कृतं यदन्नं वर्तते पक्वान्नं वर्तते तस्य स्वीकरणं न भवेत्। भक्षयित्वा तु तन्मोहात् द्विजश्चन्द्रायणं चरेत् तदेव उक्तम्। यदि मोहात् आशया यदि पक्वान्नं यदि भुज्यते तर्हि सः द्विजः चान्द्रायणं समाचरेत् इत्युच्यते। सकुल्यानां कृतान्न प्रतिग्रहेऽपि दोषो नास्ति। सूतके तु सकुल्यानां न दोषं मुनिरब्रवीत् इति स्मरणात्। सकुल्यानाम् इत्यस्य अर्थः कः? ज्ञातीनाम् इत्यर्थः। एकस्मिन् गोत्रे
ये बान्धवाः भवन्ति तदर्थं यत् अन्नं पक्वं वर्तते तत् पक्वान्नं बन्धुभिः तद्गोत्रसमुत्पन्नैः येषां पुनः आशोचं वर्तते तैः यदि गृह्यते तेषां दोषः नास्ति इत्युच्यते। तदेव उच्यते स्मृतौ एतदुक्तम् सूतके तु सकुल्यानां न दोषं मनुरब्रवीत्। मनुः एवं वदति सूतके जाताशौचे सगोत्रबन्धूनां पक्वान्न स्वीकारे दोषाभावः इति मनुरुवाच। अस्यां स्मृतौ सकुल्य इति पदस्य अर्थः कः इति चेत् ज्ञातयः इत्यर्थः। सकुल्याः इत्यस्य ज्ञातयः इत्यर्थः। अत्र दानं सकुल्येभ्योऽपि दद्यादित्याः शङ्कः सर्वेषां च सकुल्यानां द्विपदश्चतुष्पद धान्य हिरण्यादीनि दद्यात्। पुत्रजन्म समये गृहे एव बान्धवाः भवन्ति कदाचित् तदानीं तेषां कृते दानं दातुं शक्यते वा इति चेत् शङ्क इति स्मृतिकारः ज्ञातीनामपि दानं कर्तुं शक्यते इति वदति। अतः सर्वेषां ज्ञातीनां कृते द्विपदप्राणिनाम् अर्थात् दासानां दासीनां दानम् अनन्तरम् अश्वस्य गवाम् अनन्तरं चतुष्पात् प्राणिनां धान्यस्य सुवर्णस्य सर्वस्यापि दानं कर्तुं शक्यते इति शङ्कऋषिः अवोचत्। यत्तु कुमारप्रसवे नाभ्याम् अच्छिन्नायां गोधान्यवासः प्रतिग्रहेषु अदोषः इति शङ्कस्मरणम्। शङ्क इति स्मृतिकारः वदति पुत्रजन्मनि यावत्पर्यन्तं नालस्य कर्तनं न भवति तत्पूर्वं गुडस्य तिलस्य सुवर्णस्य गवां धान्यस्य वस्त्रस्य दानं यदि स्वीक्रियते तर्हि न दोषाय इति वदति। आरीतोऽपि एवं वदति गर्भनालस्य कर्तनात् पूर्वं जातकर्म करणीयं भवति। तत्र संस्कारार्थं यत् पुण्यं कार्यं कुर्वन्ति तदानीं ये दानं दास्यन्ति तेषां पुनः तत्र कर्तनानन्तरं आशौचः तेषां भवति इत्युच्यते। बैजावापः इति कश्चन स्मृतिकारः वदति गर्भनालस्य कर्तनानन्तरं जाताशौचः इति जाताशौचं शास्त्रसम्मतं वर्तते इति वदति। तदेव हारीतस्मरणं तदेव उच्यते। कुमारप्रसवेनाभ्याम् अच्छिन्नायां गुडतिलहिरण्यगोधान्यवासः प्रतिग्रहेषु अदोषः इति शङ्कस्मरणं। यदपि प्राङ्नाविच्छेदादौ संस्कारार्थं पुण्यार्थान् कुर्वन्ति छिन्नायाम् आशौचम् इति हारीतस्मरणं। यदपि छिन्नेनाभूत तत्पश्चात् सूतकं तु विधीयते इति वैजावापस्मरणम्। तत्सर्वं नालच्छेदनात् पूर्वमेव जातकर्मश्राद्धं च कर्तव्यम् इत्येवं परम्। तदाह सत्यव्रतः पुत्रजन्मनि अनाभिकृन्तनात् पुण्यं तदा जातकर्मश्राद्धं कुर्यात्। नाभिकर्तनात् पूर्वम् एव जातकर्म करणीयं भवति। तेन पुण्यम् उपलभ्यते। नान्दी श्राद्धमपि तदेव करणीयम् इति सत्यव्रता स्मृतिकारः एवं वदति। दानाद्यर्थम् अयमेव कालः प्रशस्तो भवति इत्यपि सः उवाच। अतएव जातकर्म नान्दी समाराधनाख्यं श्राद्धमपि तदानीमेव करणीयम् इति। दानप्रतिग्रहयोस्तु कृस्तं तद्दिनं प्रशस्तमेव बहुस्मृतिसम्। एवञ्च किं सिद्ध्यते बहुस्मृत्यनुसारेण एवं वक्तुं शक्यते। पूर्णरूपेण तद्दिनं दानं दातुं दानं स्वीकर्तुं पूर्णं तद्दिनं प्रशस्तम् इत्येव अभिप्रायः। एतस्मिन् विषये हारीतो वदति
जाते कुमारे पितॄणाम् आमोदात् पुण्यं तदहः इति। आमोदो हर्षः पुण्यं दानप्रतिग्रह योग्यम् इत्यर्थः। पुत्रजन्मानन्तरं पितॄणां सन्तोषो भवति, अतः तद्दिनं पूर्णरूपेण पुण्यकरं भवति इत्युवाच। हारीतोऽपि सः स्मृतौ आमोदपदं वर्तते, हर्षः सन्तोषः इत्यर्थः। स्मृतिमध्ये पुण्य इति पदमपि वर्तते, अतः दानस्य प्रतिग्रहणार्थञ्च अयमेव कालः योग्यः इत्यर्थं तत्पुण्यशब्दः वदति इति उच्यते। हरये नमः। श्रीकृष्ण।